नमस्कार। संस्कृत समाधान चैनल में आपका स्वागत है। मैं सुरेंद्र कुमार आपके सामने उपस्थित हूँ। रघुवंश महाकाव्य का द्वितीय सर्ग, जो कि कक्षा 11 और 12 में लगा हुआ है यूपी बोर्ड में, उसका कक्षा 11 के लिए प्रथम 40 श्लोकों का मूल वाचन लेकर। अथ प्रजानामधिपा प्रभाते जाया प्रतिग्राहितगन्धमाल्यां वनाय पीत प्रतिबद्धवत्सां यशोधनोधेनुऋषेर्मुमोच। तस्याः खुरन्यास पवित्रपांसुम् अपांसुलानां धुरकीर्तिनीया मार्गं मनुष्येश्वरधर्मपत्नी श्रुतेरिवार्थं स्मृतिरन्वगच्छत्। निवर्त्य राजा दयितां दयालु तां सौरभेयीं सुरभिर्यशोभिः पयोधरीभूतचतुः समुद्रां जुगोपगोरूपधरामिवोर्वीं। व्रतायतेनानुचरेण धेनोर्निषेधिशेषोऽप्यनुयायी वर्गः न चान्यस्तस्य शरीररक्षा स्ववीर्यगुप्ता हि मनोः प्रसूति। आस्वादवद्भिः कवलैस्त्रीणानां कण्डूयनैदंशनिवारणैश्च अव्याहतैश्वैर्गतैः सम्राट् समाराधनतत्परोऽभूत्। स्थितामोच्चलितः प्रयातां निषेधुषीमासनबन्धधीरः जलाभिलाषो जलमादरानां छायेव तां भूपतिरन्वगच्छत्। सान्यस्तचिह्नामपि राजलक्ष्मीं तेजो विशेषानुमितां दधानः आसीन्वराकेशकृतदानराजी अन्तर्मदावस्त इव द्विपेन्द्रः। लताप्रतानोद्ग्रथितैः सकेशैः अधेज्य धन्वा विचचारदावम् रक्षापदेशान् मुनिहोमधेनोर्वन्यान्निवेशन्निवदुष्टसत्त्वान् विसृष्टपार्श्वानुचरस्य तस्य पार्श्वद्रुमापाशुभृतां पुमस्य उदीरयामासुरिवोन्मदानाम् आलोकशब्दं वयसां विरावैः मरोत्तरयुक्ताश्च मरोत्सखाभं तामर्च्यमारादभिवर्तमानम् अवाकिरन्बाललताः प्रसूने आचारलाजै इव पौरकन्याः धनुर्भृतोऽप्यस्य दयार्द्रभावम् आख्यातमन्ताकर्णे विशङ्कै विलोकयन्त्यो वपुरापुरक्षणां प्रकामविस्तारफलं हरिण्यः साकीचकैमारुतपूर्णरन्ध्रैः कूजद्भिरापादितवंशकृत्यं
सुश्रावकुञ्जेषु यशा समुच्चये उद्गीयमानं वनदेवताभिः रिक्तस्तुषारै गिरिनिर्झराणाम् अनोकः कम्पितपुष्पगन्धी तमातपक्लान्तमनातपत्रम् आचारपूतं पवनः सिषेवे सशामवृष्ट्यापि वनादवाग्निः आसीद्विशेषा फलपुष्पवृद्धिः ऊनं सत्त्वेषु अधिको बबाधे तस्मिन् वनं गोप्तरिगाहमाने सञ्चारपूतानि दिगन्तराणि कृत्वा दिनान्ते निलयाय गन्तुं प्रचक्रमे पल्लवरागताम्रा प्रभापतङ्गस्य मुनेश्च धेनुः तां देवतापेत्रतिक्रियार्थाम् अन्वग्ययौ मध्यमलोकपालः बभौ च सा तेन सतां मतेन श्रद्धेव साक्षाद्विधिनोपपन्ना स पल्लवोत्तीर्णवराहयूथान् आवासवृक्षोन्मुखबर्हिणानि ययौ मृगाध्या सितशान्वलानि श्यामायमानानि वनानि पश्यन् आपीनभारोद्वहना प्रयत्नाद् गृष्टिर्गुरुत्वाद् वपुषो नरेन्द्रः उभावलञ्च क्रतुरञ्चिताभ्यां तपोवनावृत्ति पथं गताभ्याम् वसिष्ठधेनो अनुयायिनं तम् आवर्तमानं वनितावनान्तात् पपौ निमेषालसपक्ष्मपङ्क्तिः उपोषिताभ्यामिव लोचनाभ्याम् पुरस्कृता वर्त्मनि पार्थिवेन प्रत्युद्गता पार्थिवधर्मपत्न्या तदन्तरे सा विदराजधेनुः दिनक्षपामध्यगतेव सन्ध्या वत्सोत्सुकापि स्मितामितां सपर्यां प्रत्यगृहीत्सेति ननन्दतुस्तौ भक्त्योपपन्नेषु हि तद्विधानां प्रसादचिह्नापि चिह्नानि पुरः फलानि गुरो सदारस्य निपीडपादौ समाप्य साध्यं च विधिं दिलीपः देहदोहावसाने पुनरेव दोग्धिं भेजे भुजोच्छिन्नरिषु रिपुनिषण्णाम् तामन्तिकन्यस्तबलीपदीपान् मन्वान् गोप्ता गृहिणी सहाय तामन्तिकन्यस्तबलीपदीपाम् अन्वास्य गोप्ता गृहिणी सहाय क्रमेण सुप्ता अनुसंविवेश सुप्तोत्थितां प्रातरनुदतिष्ठत् इत्थं व्रतं धारयतः प्रजार्थं समं महिष्या महनीयकीर्ते सप्तव्यतीयुस्त्रिगुणानि तस्य दिनानि दीनोद्धरणोचितस्य अन्ये दुरात्मानुचरस्य भावं
जिज्ञासमाना मुनिहोमधेनुः गङ्गाप्रपातान्तविरूढशश्वं गुरोर्गुरोर्गौहरणामिवेश स दुष्प्रधर्षा मनसापि हिंस्रये इत्यादृशो प्रहिते क्षणेन अलक्षिताभ्युत्पतनो नृपेण प्रसह्य सिंहाकिलतां चकर्ष तदीयम् आक्रन्दितमार्तसाधोः गुहा निबद्ध प्रतिशब्ददीर्घम् रश्मीष्व्यादाय नरेन्द्रसक्तां निवर्तयामास नृपस्य दृष्टिम् सपाटलायां गवितस्थिवांसं धनुर्धरः केसरिणं ददर्श अदेत्यकायामिव धातुमय्यां लोध्रद्रुमासानुमता प्रफुल्लम् ततो मृगेन्द्रस्य मृगेन्द्रगामी वधाय वध्यस्य शरं शरण्यः जाता विषङ्गो नृपतिर्निषङ्गात् उद्धर्तुमैच्छत् प्रसवो धृतारी वामेतरस्तस्य कराः प्रहर्तुर्नखप्रभाभूषितकङ्कपत्रे सक्ताङ्गुलिसायकपुङ्ख एव चित्रापितारम्भ इवावतस्थे बाहूपतिष्ठम्भविवृद्धमन्युः अभ्यङ्गमागस्कृतमस्पृशद्भिः राजा स्वतेजो विरदय्यतान्तर्भोगीव मन्त्रौषधिरुद्धवीर्यम् तामरीयगृह्यं निगृहीतधेनुर्मनुष्यवाचा मनुवंशकेतुं विस्माययन्स्मितमात्वृत्तो सिंहोरुसत्वं निजगादसिंह अलं महीपाल तव श्रमेण प्रयुक्तमप्यस्त्रमितो वृक्षा स्यात् न पादपोन्मूल न शक्तिरंहः शिलोचये मूर्छति मारुतस्य कैलासगौरं वृषमारुरक्षो पदार्पणानुग्रहपूतपृष्ठम् अवेहि मां किङ्किरमष्टमूर्ते कुम्भोदरं नाम निकुम्भमित्रम् अमुं पुरः पश्यसि पुत्रीकृतोऽसौ वृषमध्वजेन हे यो हेमकुम्भस्तननिःसृतानां स्कन्दस्य मातुः पयसां रसज्ञः कण्डूयमानेन कटं कटादि कदाचिन् द्वयन्याद्वीपेनोन्मथिता त्वगस्य अथैनमद्रेस्तनया शुचोश्च सेनान्यमालीढमिवासुराश्रये तदा प्रभृत्येव वनद्वीपानां त्रासार्थमस्मिन् अहमदुद्रीकुकुक्षौ व्यापारितशूलभृता विधाय सिंहत्वम् अंकागतसत्त्ववृत्तिः तस्यालमेषा श्रुतितस्य तृप्त्यै
प्रदिष्टकाला परमेश्वरेण उपस्थिता शोणितपारणा मे सुरदुषाश्चन्द्रमसो सुधेव स त्वं निवर्तस्व विहाय लज्जां गुरो भवान् दर्शितशिष्यभक्तिः शस्त्रेण रक्ष्यं यदशक्य रक्षं न तद्यशा शस्त्रभृतां क्षिणोति इति प्रगल्भं पुरुषाधिराजो मृगाधिराजस्य वचो निशम्य प्रत्याहतास्त्रो गिरिशप्रभावात् आत्मन्यवज्यां शिथिलीचकार प्रत्यब्रवीचैनमिषु प्रयोगे तत्पूर्वभङ्गे वितथा प्रयत्नः जडीकृतत्रयम्बकवीक्षणेन वज्रं मुमुक्षन्निव वज्रपाणिः संरोद्धचेष्टस्य मृगेन्द्रकामं हास्यं वचस्तद्यहं विवक्षुः अन्तर्गतं प्राणभृतां हि वेद सर्वं भवान् भावमतो विधास्ये मान्यासमे स्थावरजङ्गमानां सर्गस्थितिप्रत्यवहारहेतुः गुरोरपीदं धनमाहिताग्नेर्नश्यत्पुरस्तादनुपेक्षणीयम् स त्वं मदीयेन शरीरवृत्तिं देहेन निर्वर्तयितुं प्रसीद दिनावसानोत्सुकबालवत्सां विसृज्यतां धेनुरियं महर्षे अथान्धकारं गिरिगौहराणां दंष्ट्रा मयूखैः कुर्वन् भूयासभूतेश्वरपार्श्ववर्ती किञ्चिद्बिहस्यार्थपतिं बभाषे एकातपत्रं जगतः प्रभुत्वं नवं वयाकान्तिमदं वपुश्च अल्पस्य हेतोर्बहुहातुमिच्छन् विचारमूढा प्रतिभासि मे त्वं भूतानुकम्पा तव चेदियं गौ एका भवेत् स्वस्तिमती त्वदन्ते जीवन् पुनः षड्पप्लवेभ्यः प्रजानाथ पितेव पासि अथैकधेनोऽपराधचण्डात् गुरो कृशानुप्रतिमाद्बिभेषि शक्योऽस्य मन्युर्भवता विनेतुं गां कोटिशः स्पर्शयतां घटोऽग्नि तद्रक्षकल्याणपरम्पराणां भोक्तारमूर्जस्वलमात्मदेहं महीतलस्पर्शनमात्रभिन्नं वेद्धं हि राज्यं पदमेन्द्रमाहुः एतावदुक्त्वा विरते मृगेन्द्रे प्रतिस्वनेनास्य गुहागतेन शिलोच्चयोऽपि क्षितिमालमुच्चये प्रीत्या तमेवार्थमभाषतेव निशम्य देवानुचरस्य वाचं मनुष्यदेवः पुनरप्युवाच
धेन्वा तदध्यासितकातरक्षा निरीक्ष्यमाणः सुतरां दयालुः। क्षतात् किल त्रायतैदुदग्रः क्षत्रस्य शब्दो भुवनेषु रूढः। राज्येन किं तद् विपरीतवृत्ते प्राणे उपक्रोशमलीमसर्वा। कथं नु शक्योऽनुनयो महर्षेर् विश्राणनाञ्चान्यपयस्विनीनाम् इमामनूनां सुरभेरवेहि रुद्रौजसा तु प्रहृतं त्वया स्याम्। सेयं स्वदेहार्पणनिष्क्रियेण न्यायमया मोचयितुं भवतः न पारणा स्याद् विहिता तवैवं भवेदलुप्ताश्च मुनेः क्रियार्थम्। भवानपीदं परवान वैति महान् हि यत्नस्तव देवदारौ स्थातुं नियोक्तुर्नहि शक्यमग्रे विनाश्य रक्ष्यं स्वयमक्षतेन। किमप्यहिंसस्तव चेन्मतोऽहं यशः शरीरे भव मे दयालुः। एकान्तविध्वंसि शुशुमद्विधानां पिण्डेष्वनास्था खलु भौतिकेषु। सम्बन्धमाभाषणपूर्वमाहूत सा वृत्तासनौ सङ्गयुतोर्वनान्ते तन्भूतनाथानुगनार्हसि त्वं सम्बन्धिनो मे प्रणयं विहन्तुम्। तथेति गामुक्तवते दिलीपः सद्यापतिष्ठं भविमुक्तबाहुः। सा न्यस्तशस्त्रो हरये स्वदेहम् उपायनयत् पिण्डमिवाविशस्यम्। तस्मिन् क्षणे पालयितुं प्रजानाम् उत्पश्यता सिंहनिपातमुग्रम्। अवाङ्मुखस्योपरि पुष्पवृष्टि पपात विद्याधर हस्तमुक्ता। उत्तिष्ठ वत्सेत्यमृतायमानं वचो निशम्योत्थितमोत्थितासन्। ददर्श राजा जननीमिव स्वां गामग्रता प्रस्रविणीं नृसिंहम्। तं विस्मितं धेनुरुवाच साधो मायामयोद्भाव्य परीक्षितोऽसि। दिशि प्रभावान् मयि नान्तकोऽपि प्रभु प्रहर्तुं किमुतान्यहिंस्रा। भक्त्या गुरौ मयि अनुकम्पया च प्रीतास्मि ते पुत्रवरं वृणीष्व। न केवलानां पयसां प्रसूति अवेहि मां कां दुधां प्रसन्नाम्। ततः समानीय समानितार्थी हस्तौ स्वहस्तार्जितवीरशब्दः। वंशस्य कर्तारमनन्तकीर्तिं सुदक्षिणायां तनयं ययाचे। सन्तानकामाय तथेति कामं राजे प्रतिशोत्यपयस्विनी सा। दुग्ध्वापयापत्
नेत्रपुटे मदीयं पुत्रोपभङ्क्षेति तमादिदेश वत्सस्य होमार्थविधेश्च शेषं दिशेदनुज्ञाम् अधिगम्य मातः औधस्यमिच्छामि तवोपभोक्तुं संष्ठांशमूर्व्या इव रक्षिताया इत्थं क्षितीशेन वसिष्ठधेनुर्विज्ञापिता प्रीततरा बभूव तदन्विता हैमवता कुक्षे प्रत्ययाय व्याश्रममंशं श्रमेण तदन्विता हैमवता च कुक्षे प्रत्याययावाश्रममंशमेण तस्या प्रसन्नेन्दुमुखा प्रसादं गुरो नृपाणां गुरवे निवेद्य प्रहर्षचिन्नानुमितं प्रियायै शशसं सवाचा पुनरोक्त एव सानन्दनिस्तन्नियमानन्दितात्मा सद्वत्सलो वर्षहुतावशेषं पपौ वसिष्ठेन कृताभ्यनुज्ञः शुभ्रं यशो मूर्तिमिवातितृष्णः व्रतार्थयोक्तव्रतपारणान्ते प्रस्थानिकं स्वास्थ्ययनं प्रयुज्य तौ दम्पती स्वां प्रतिराजधानीं प्रस्थापयामास वशिष्ठः प्रदक्षिणीकृत्य हुतं हुताशम् अनन्तरं भर्तुरनुन्धतीं च धेनुं सवत्सां च नृपाप्रतस्थे सन्मङ्गलोदग्रतरप्रभावः श्रोत्राभिरामाध्वनिना रथेन सधर्मपत्नी सहिता सहिष्णु यायावनुद्धात सुखेन मार्गं स्वेनेन पूर्णेन मनोरथेन तमाहितौत्सुक्यमदर्शनेन प्रजाः प्रजार्थव्रतकर्षिताङ्गं नेत्रै पपुस्त्रीप्तिमनाम्नुवद्भिर्नवोदयं नाथमिव औषधीना पुरन्दरश्रीपुरमुत्पताकं प्रविश्य पौरैरभिनन्द्यमानः भुजे भुजङ्गेन्द्रसमानसारे भूयास भूमेधुरमास सञ्जः अथ नयनसमुत्थं ज्योतिरत्रेवरिवद्यौ अथ नयनसमुत्थं ज्योतिरत्रेरिवद्यौ सुरसरिदिवतेजो वहनिष्ठयतमैषं नरपतिकुलभूत्यै गर्भमाधत्तराजी गुरभिरनिविष्टं लोकपालानुभावै गुरभिरनिविष्टं लोकपालानुभावै इति रघुवंश महाकाव्य द्वितीय सर्गः। इस प्रकार से द्वितीय सर्ग का मूल वाचन समाप्त होता है। ये कक्षा 12 और 11 अथवा प्रतियोगी परीक्षाओं में भी ये द्वितीय सर्ग लगा हुआ है, उनके लिए भी ये कक्षा उपयोगी सिद्ध होगी, ऐसी मैं आशा करता हूँ। धन्यवाद। अगली कक्षा में मिलेंगे रघुवंश या कोई और ग्रंथ लेकर के, रघुवंश का प्रथम सर्ग अथवा किसी और ग्रंथ के साथ। धन्यवाद।